নাই বান্ধে। ନମସ୍କାର, ଶୁଭ ସନ୍ଧ୍ୟା। ଆଜି ଆମ ଟ୍ୟୁସନରେ ସରସ୍ୱତୀ ପୂଜା ହେଉଛି। ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ବ୍ରାହ୍ମଣ ଆସିନାହାନ୍ତି, ଆସିଲେ ପୂଜା ହେବ। ଦେଖନ୍ତୁ, ଆମର ପୂଜା ମଣ୍ଡପ ପୁରା ରେଡ଼ି ହେଇକି ଅଛି। ବ୍ରାହ୍ମଣ ଆସିଲେ ପୂଜା ଆରମ୍ଭ ହେବ ଏବଂ ପୁରା ପୂଜାର ଭିଡ଼ିଓ ଆପଣଙ୍କୁ ସେୟାର କରିବୁ। ସମସ୍ତେ ଦୟାକରି like and share and comment କରିବେ। ରହିଲୁ, ଜୟ ଜଗନ୍ନାଥ। हस्ते पुष्पाक्षतं गृहीत्वाहम् आयुः देहि, यशो देहि, श्रियं देहि तमेव चाहं, पुत्र पौत्र प्रभूतं च देहि मे गणनायकं। गणपते पूजां पुष्पाणि यस्य लोम्नि स्था मेघाः सिन्धु सागर निमग्नाः मुख्य समुद्र स्वतारेः तस्मै यत्पनेः नमरुणाय पूजां पुष्पाणि इन्द्रादयः सुराः सर्वे नाना सूर्य समाङ्गारकज्ञः दिवासुकराहवः केतुरेतु प्रयच्छन्तु मर्मायुबलमुदम् आदित्यादिरमग्रगुप्ताङ्गदुर्वाभरकृतपुष्पाणि ऊसुरः इन्द्रादयः सुराः सर्वे नानालङ्कारभूषिताः अभीष्टफलदा सन्ताः पान्थादिक्पः पान्थवासराः इन्द्रादयः पुष्पाणि ऊसुरः तनेश्वरी नमस्तुभ्यं हुं रूपस्वच्छ प्रदायिनी स्थानकामप्रदे देवीः मङ्गलकारिणी ग्रामदेवताय पुष्पाणि। ॐ लक्ष्मीकिरा समुद्रराजकन्याः श्रीरङ्गधामेश्वरीः दासीभूत समस्त देववनिताः लौकिकदीपाङ्कुराः श्रीमान् मन्दकटाक्षलब्धयोः ब्रह्मेन्द्र गङ्गाधरां रामकल्लेककुटुम्बीश्वरसिदाहं वन्दे मुकुन्दं प्रियाम्। ॐ तं चन्द्रहासं सकृदासं सुरेशं जं जं जगतमातहं जगदरहिताजुगिञ्जपुरं डं डं नाकिनि कडं रूपसहितं डाकः कप्रकं ठं ठं ठकडक शब्दं त्रैविधताचिखण्डं भं भं भृगनादः रतनं रतमटगद्धभूमिकम्पं धुं धुं धुमरवरिणं प्रकटरतनं रविचण्डी खं खं खत् महत्मनोहरमात्रावदकालिः इष्टदेवताः पूजाङ्ग दुर्वा पदक्षत पुष्पाणि भूषणः। ॐ पयः पृथिव्याः पय औषधिद पय दिवन्त्रिके पय ध्यापयस्पति सन्तोर्म्यहम् इति क्षिरहम्। ॐ दधिक्रामकारीशं धिन्नोरसस्यवादिनं सुरवीरं प्राय भूषितारि सन्तधिः। ॐ तेजस्वी शुक्रवतीं समृतवशिरामनामसित्यं देवानगुणं जनमिति युतहयम्। ॐ मधु मधु मधुवादारुत्यन्ये मधुकिन्दशितन्ये सारण्य भजनति सन्दोषति मधुः। ॐ तं प्रसुभूषिष्य गौरविषमतिः नो भगवते वासुदेवाय नमः। ॐ भूर्भुवः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। पञ्चामृते शोधेन इति सकलद्रुपणि द्रुपणिः प्रोक्षणी प्रसयते हे हे। ନା। गङ्गे सदोनि चैव गोदावरी सरस्वतीः नर्मदे सिन्धु कावेरीः जलेऽस्मिन् सन्निधिं कुरु। कुरुक्षेत्र गया गङ्गा प्रभास पुष्पं च एतानि पुण्यतीर्थानि देवदत्तमङ्गले भों देवः। ॐ गन्धं धराधरदरसा नित्यपुष्टकरेष्णिः ईश्वरी सर्वभूतानां तमिहो पये मे श्रियः। ॐ सिन्धुरिव प्राधनेषु घनासु वात्रिम्य पतिं निजिवा घृतस्य धारारुष्टनवारेः काष्ठान्नभीतिर्नमः। বইটা নেই। ଲଗା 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 ହଁ ଭାଇ ଅଛି। ଲଗା ହେଲା କି? ଲଗେଇଲ ତ? ତାହେଲେ ତାହେଲେ ଆଗକୁ ଆଗକୁ ଚାଲ, ଆଗକୁ ଚାଲ। ହେଲା ତ ଆଉ ଗୋଟେ ଥର ଆଉ। ଆଉ କର ରାଜ ଦେଖିଲେ ଦେଖିଲେ କାହା ହଉଛି ରେ? ହେଲା ରେ, ଉଠେ ଉଠେ, ଚାଲ ଚାଲ। ପଡ଼ିଗଲା ଗୋଟେ ଗୋଟେ ଟ୍ରି ଆଳତି କରୁଛନ୍ତି। ଆରେ ବାପାକୁ ନଗେ ପରା, ଯା କହି ଡାକଲ, ଯା ଡାକରେ ବାପାକୁ ଡାକରେ ଜହରି ହାତୀ ହେଲା ହାତ ଉଠ ନଗେ ପରେ ନାହିଁ ଆସେ କର ବୁଝିବ। ଆଉ ଗୋଟେ ଅଛି ନା ଥାଉ? ହେଇଛି ଅଛି। ଆଲତି ଆଲତି ନିବିଯିବ। ହଁ ଚଳିବ, ଆଉ କଣ କରିବ? ଏତେ ବେଗି ଲିଭିଗଲି କଣ ବେଲେ, ଆଉ କଣ କଥା ମାରିଲା ହେଲା? ହଁ ହସିଲେ କଣ ହେଲା? ହେଲା ତ ଆଉ। ଏ ରାହୁଲ ଉଠୁନ ବେ। କିଛି କହନା। ଏ ଲଗେଇ ତମେ ହେଲେ ଆସ, ଧରି ଫୋନ କରିଦେଇ ଆସ, ସେ ରିମୋଟ ଧରି ଆରି। ଓମ୍ ଉଗ୍ର ଶୂନ୍ୟ ପ୍ରଶାନ୍ତಂ ମଣିମୟ ମୁକୁଟ ଭଗଦାନାହଂ ପଞ୍ଚতুଲ୍ୟ ବନ୍ଦେ ଧର୍ମः ନିରସ୍ତ ହରିମୁଖୋ ପାପାତ୍ମଭୀତିପ୍ରଦः ध्याये नित्यं महेशं रथतवीविभोः चारुचन्द्रावतंसं ବସ ବସ। विश्वाजं विश्वं निखिलभयहरं पञ्चविक्रत्रिनेत्रः हस्तहस्तभङ्गचन्द्रवदनः लम्बोदरः सुन्दरः प्रसन्नने मधुबन्धरुद्धमधुपः गलोन्नस्थलेन दन्ताघात विदारितरियुद्धे सिन्दूरसुभाकरं वन्दे शैलसुतास्त्वगतिः सिद्धिपदकामदं। तुमेव पिता स्वमाता तुमेव तुमे बन्धु सखा तुमेव तुमे विद्यां धर्मं तुमेव तुमे सर्वं मम देव देवं। मन्त्रहीनं क्रियाहीनं भगतिहीनं दिनेश्वरे सुरेश्वरे যদবদিতম ময়া দেবী পুষ্পাঞ্জলি সমর্পয়ামি। ଯା ଭୋଗ ହେଲା। मन्त्रहीनं क्रियाहीनं କ୍ୟାମେରା ମୁନିଆ ମାନେ, ମୁନିଆ ମାନେ ଦେଖିଲା ଚାଲୁ ଟିକେ ଆଉ। ବୋଲେ କଣ? आम काकी दिया। पुण्यहं पुण्यं पुण्यमस्तु विज्ञाप्यमुचितः गो ब्राह्मणभ्यं शुभं भवतु राज्ञं प्रदानं सन्तिरे होतु हो हो। नागस्य गोत्रस्य सुनादासनहं धर्मार्थकाम। ସେ ତ ଡରି ଯାଇ ଶୋଇ ପଇଲା ତ ଦେଖିକି ଆଦିତ୍ୟ। शुभं भवतु शुभं भवतु शुभं भवतु हो हो। श्री शुभमस्तु, श्री शुभमस्तु, श्री शुभमस्तु। वेदोक्ता मन्त्र सिद्धि सन्तोः विपद घनन्त सहस्र भानव समिता स्वप्न कामधेनवः अपार संसार समुद्र सहित भेः ब्राह्मणादे पुनन्दुते हे नमः। अहोरात्रे पार्श्व नक्षत्राणि ଖାସମ ଯାଉଛି କେଠାରେ ହେଲା ରେ, ସେତିକି ହେଲା, ହେଲା। ଚାଉଳ ପକେଇ ଦେଇକିଲ। ଆସ ମୁଣ୍ଡ। ହାଏ, ଆଜି ହେଉଛି ସରସ୍ୱତୀ ପୂଜା। ଦେଖନ୍ତୁ ଆମର ସରସ୍ୱତୀ ମାଆଙ୍କୁ ଆଜି ପୂଜା ହେଇଯାଇଛି। ଏଇ ଯେଉଁ ମଣ୍ଡପ ତିଆରି ହେଇଛି, ଏଇ ଆମର ପିଲାମାନେ ସବୁ କରୁଛନ୍ତି ଏଇ ମଣ୍ଡପର ପ୍ରସ୍ତୁତି। ଦେଖନ୍ତୁ କିଏ କ'ଣ କରୁଛ, କହିଲେ ରେ ବାବୁ। ଟେଣ୍ଟ ଆଣିଛି ଏବଂ ଟେଣ୍ଟ। ତୁ କ'ଣ କରୁଛୁ ରେ? କନା ଆଣିଛି, କନା ଭିଡ଼ି। ଟେଣ୍ଟ ସବୁ ଭିଡୁଛ କି ରେ? ଶାଢ଼ୀ ଫାଢ଼ୀ ଭିଡ଼ା ଭିଡ଼ି କରୁଛ ଆଁ? ଅମିତ ସବୁ ତମକୁ ସହଯୋଗ କରୁଛି ଆଁ? ଅମିତ କ'ଣ କରୁଛି? ମୁଁ ସହଯୋଗ କରୁଛି ଆଉ ଯାହା ହେଲେ ମୁଁ। ହଁ, ପିଲାମାନଙ୍କ ସମସ୍ତଙ୍କ ସହଯୋଗରେ ଆଉ ତାଙ୍କ ଟ୍ୟୁସନ ସାର୍ ଅମିତଙ୍କ ଦ୍ୱାରା ଏସବୁ ପ୍ରସ୍ତୁତ ହେଇଛି। ଆଜି ଭଲରେ ପୂଜା ହେଲା। ପୂଜା ଭଲ ଲାଗିଲା ତ ସମସ୍ତଙ୍କୁ? ହଁ ଭାଇ। ଆଁ? ହଁ ଭାଇ। ଜୟ ମା ସରସ୍ୱତୀ କି ଜୟ।